द्वादश सर्गः हनुमद्विषादः। सतस्य मध्ये भवनस्य मारुतिः लतागृहांश्चित्रगृहान्निशागृहान् जगाम सीताम् प्रतिदर्शनोत्सुको न चैव ताम् पश्यति चारुदर्शनाम्। स चिन्तयामास ततो महाकपिः प्रियामपश्यन् रघुनन्दनस्य ताम्। ध्रुवम् न सीता ध्रियते यथा न मे विचिन्वतो दर्शनमेति मैथिली। सा राक्षसानाम् प्रवरेण जानकी स्वशील संरक्षक तत्परा सती। अनेन नूनम् प्रतिदुष्टकर्मणा हता भवेदार्यपथे वरे स्थिता। विरूपरूपा विकृता विवर्चसो महाननादीर्घविरूपदर्शनाः। समीक्ष्य सा राक्षस राजयोषितो भयाद्विनष्टा जनकेशरात्मजा। सीतामदृष्ट्वा ह्यनवाप्य पौरुषम् विहृत्य कालम् सह वानरैश्चिरम्। न मेऽस्ति सुग्रीव समीपगागतिः सुतीक्ष्णदण्डो बलवांश्च वानरः। दृष्टमन्तःपुरम् सर्वम् दृष्टा रावणयोषितः। न सीता दृश्यते साध्वी वृथा जातो मम श्रमः। किन्नु माम् वानराः सर्वे गतम् वक्ष्यन्ति सङ्गताः। गत्वा तत्र त्वया वीर किम् कृतम् तद्वदस्व नः। अदृष्ट्वा किम् प्रवक्ष्यामि तामहम् जनकात्मजाम्। ध्रुवम् प्रायमुपैष्यन्ति कालस्य व्यतिवर्तने। किम् वा वक्ष्यति वृद्धश्च जाम्बवानङ्गदश्च सः। गतम् पारम् समुद्रस्य वानराश्च समागताः। अनिर्वेदश्रियो मूलम् अनिर्वेदः परम् सुखम्। अनिर्वेदो हि सततम् सर्वार्थेषु प्रवर्तकः। करोति सफलम् जन्तोः कर्म यत्तत्करोति सः। तस्माद् अनिर्वेदकरम् यत्नम् चेष्टेहमुत्तमम्। भूयस्तावद्विचेष्यामि न यत्र विचयकृतः। अदृष्टांश्च विचेष्यामि देशान् रावणपालितान्। आपानशाला विचिताः तथा पुष्पगृहाणि च। चित्रशालाश्च विचिता भूय क्रीडागृहाणि च। निष्कुटान्तररथ्याश्च विमानानि च सर्वशः। इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे। भूमिगृहांश्चैत्यगृहान् गृहातिगृहकानपि। उत्पतन्निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः। अपावृण्वंश्च द्वाराणि कपाटान्यवघाटयन्। प्रविशन्निष्पतंश्चापि प्रपतन् उत्पतन्नपि। सर्वमप्यवकाशं स पिचचार महाकपि। चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते। रावणान्तःपुरे तस्मिन् यम् कपिर्न जगामसः। प्राकारान्तररथ्याश्च वेदिकाश्चैत्यसंश्रयाः। दीर्घिकाः पुष्करिण्यश्च सर्वम् तेनावलोकितम्। राक्षस्यो विविधाकारा विरूपा विकृतास्तदा। दृष्टा हनुमता तत्र न तु सा जनकात्मजा। रूपेणा प्रतिमा लोके वरा विद्याधरस्त्रियः। दृष्टा हनुमता तत्र न तु राघवनन्दिनी। नागकन्या वरारोहाः पूर्णचन्द्रनिभाननाः। दृष्टा हनुमता तत्र न तु सीता सुमध्यमा। प्रमथ्य राक्षसेन्द्रेण नागकन्या बलाद्धृताः। दृष्टा हनुमता तत्र न सा जनकनन्दिनी। सोपश्यंस्तान् महाबाहुः पश्यंश्चान्यावरस्त्रियः। विषसादमुहुर्धीमान् हनुमान् मारुतात्मजः। उद्योगम् वानरेन्द्राणाम् प्लवनम् सागरस्य च। व्यर्थम् वीक्षानिलसुतश्चिन्ताम् पुनरुपागमत्। अवतीर्य विमानाच्च हनुमान् मारुतात्मजः।
चिन्तामुपजगामाथ शोकोपहतचेतनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24सहस्रिकायाम् संहितायाम् सुन्दरकाण्डे हनुमद्विषादो नाम 12 सर्गः।